नमस्कारः मित्राणि, मम नाम दर्शनः। अद्यतने दिवसे अहमस्मि उपस्थितोऽत्र संस्कृतसम्भाषणे कानि काठिन्यानि सन्ति तेषां निवारणोपायं च दातुं। तर्हि स्वागतमस्ति भवतां भवतीनां च सर्वेषां दर्शनसंस्कृतप्रसारिण्याः प्रथमे प्रकरणे। आदौ अहं ब्रवीमि, पञ्चधा कारणानि सन्ति यानि विशेषरूपेणैव संस्कृतवक्तॄन् व्यथयन्ति। प्रथमं कारणं वर्तते अनुवादचन्द्रिकाभिः संस्कृतशिक्षणम्। अनुवादचन्द्रिकायां तथा समस्या तु कापि नास्ति, किन्तु संस्कृते प्रथमचरणे एव प्रवेष्टुं तस्य प्रयोजनं भवेत्, न सर्वदा तत् प्रयुज्येत मम वाञ्छा इति वर्तते। यदि सर्वदा तस्य प्रयोजनं भवति तर्हि कथम् आत्मसात् कर्तुं, संस्कृतमन्तर्मनसि आत्मसात् कर्तुं तद्भावना आयाति नायाति। तर्हि यानि काव्यानि यानि पुस्तकानि ये ग्रन्थाः संस्कृते एव लिखितानि लिखिताश्च सन्ति तेषामेव अध्ययनं कर्तव्यमस्ति। वयं देववाण्यै व्यवहारिकस्वरूपं च कारणेनानेनैव दातुं न समर्थाः। द्वितीयं कारणं वर्तते अशुद्धीनां भयेन। अशुद्धीनां भयं तु सर्वत्र वर्तते। यदि कोऽपि विद्वद्भिः अशुद्धिर्जायते तर्हि पापमिव लक्ष्यते, किन्तु अशुद्धिस्तु न पापमिव। साद्विदमुच्यते च वाच्यमसाधु छात्राणां शिशोः मधुरलोहल, शिशोः मधुरलोहल इति ताते ताते इति कुर्वन्ति शिशवः। तथैव वाच्यमसाधु छात्राणां शिशोः मधुरलोहल न प्रथमतुषारेण उपमा, न प्रथमतुषारेण गिरेः कनकमण्डलः सर्वविद एव। तर्हि न अक्षम्यो अपराधो वर्तते अशुद्धिः, तर्हि तस्य निवारणं तु भवेत् व्याकरणेन सह, किन्तु न प्रथमयत्नेन कर्तुं शक्नुमः वयं, वयमेव छात्राः, न वयं सङ्गणकमिव। तृतीयं कारणं वर्तते समानशब्दक्रमः। संस्कृतभाषायाः वैशिष्ट्यं विद्यते यत् यदि शब्दक्रमः इतस्ततः भवति तर्ह्यपि अर्थे तथा न भिन्नता दृश्यते, किन्तु भावनायाम्। उदाहरणार्थम्, अहं वसामि, अहं खादामि, तन्न शोभते। गच्छाम्यहं, खादाम्यहं, वसाम्यहं, शोभते तत् सर्वत्रैव। तर्हि सम्भाषणे तेषां प्रयोजनं भवेत्, न सर्वदा कर्ता कर्म क्रिया इति। कर्ता कर्म क्रिया, क्रिया कर्म कर्ता, सर्वेषामपि क्रमाणां प्रयोजनं भवेत्। तत्र भावनायां परिवर्तनं भवति। यदि हर्षवेला वर्तते तर्हि अहं गच्छामि इत्यपि शोभते, किन्तु क्रुद्धवेलायां तन्न शोभते, गच्छाम्यहम् इति शोभते। तर्हि इतस्ततः क्रमेण च। तत्र चतुर्थं कारणं वर्तते संस्कृतस्य कृते, संस्कृतसम्भाषणस्य कृते मित्राणि न प्राप्यन्ते, न सन्ति तत्र मित्राणि, केन सह सम्भाषणं कर्तव्यं। सत्यमुक्तं भवता, भारतवर्षीयाणां विडम्बनीयं वर्तते यत् संस्कृतवाक्कला तु दूरतस्तिष्ठति, संस्कृतस्य अवबोधनमपि न भवति जनैः। तर्हि एतस्मिन् समये निवारणोपायमस्ति यत् स्वकीयकोष्ठे भूय एकाकी भूय आत्मना सह एव सम्भाषणं भवेत्। आत्मनो भाषा संस्कृतमिति श्रुतं न वा, तर्हि एव आत्मना सह सम्भाषणं कुर्युः। पञ्चमं कारणं वर्तते संस्कृतभाषा अतीव जटिलव्याकरणसम्बलिता भाषा इति, किन्तु मिथ्याप्रचारोऽयं वर्तते, न तथा जटिलमपि वर्तते संस्कृतव्याकरणं। किन्तु एतस्य निवारणोपायमेकमेव तिष्ठति तत्र, तदस्ति सारं ग्राह्यं फल्गुपास्य। तथा च साद्विदमुच्यते किल शब्दशास्त्रं स्वल्पं तथायुर्बहवश्च विग्राह्यं चोपास्य फल्गु हंसैर्यथा क्षीरमिवाम्बुमध्या। प्रसारणं दृष्टवन्तो भवन्तः, एतस्य कृते धन्यवादान् अहमर्पयामि। सदस्यतां च गृहाणां नमस्कारः।